వైభవంగా రాఘవేంద్ర స్వామి ఆరాధనోత్సవాలు. షామీర్పేట న్యూస్ టుడే. తూంకుంట పురపాలికలోని శ్రీ గాయత్రి మహాక్షేత్రంలో శ్రీ రాఘవేంద్ర స్వామి 353వ ఆరాధనోత్సవాలు సోమవారం సాయంత్రం ధ్వజారోహణం, గోపూజతో ప్రారంభమయ్యాయి. రాఘవేంద్ర స్వామి ఉపాసకులు, ఆలయ వ్యవస్థాపకులు డాక్టర్ ఎస్విఎల్ఎన్ మూర్తి పర్యవేక్షణలో వేద పండితుల మంత్రోచ్చరణల మధ్య పూజలు నిర్వహించారు. గణనాయకాయ గణదైవతాయ గణాధ్యక్షాయ ధీమహి గుణశరీరాయ గుణమండితాయ గుణేశానాయ ధీమహి గుణాతీతాయ గుణాధీశాయ గుణప్రవిష్టాయ ధీమహి एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय भालचन्द्राय श्रीगणेशाय धीमहि एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि अपवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरश्रुतिः पुण्डरीकाक्ष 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 हस्तं रक्षाय स्वाहा ॐ नारायणाय स्वाहा ॐ माधवाय स्वाहा ॐ गोविन्दाय नमः ॐ विष्णवे नमः ॐ मधुसूदनाय नमः ॐ त्रिविक्रमाय नमः ॐ वामनाय नमः ॐ श्रीधराय नमः ॐ ऋषिकेशाय नमः पद्मनाभाय नमः ॐ दामोदराय नमः ॐ श्रीकृष्णपरब्रह्मणे नमो नमः उत्तिष्ठन्तु भूतपिशाचाः ये भूम्भारकाः येषां विरुम्भवः ॐ शुभः ॐ महः ॐ जनः ॐ तपः ॐ सत्यं नच्छवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापो ज्योतिरसोमृतं ब्रह्म भूजम्बूद्वीपे भरतवर्षे भरतखण्डे मेरो दक्षिण दिग्भागे वेद गायत्री देवी क्षेत्रे समस्त देवता ब्राह्मण हरिहर गुरुचरण सन्निधोऽस्मिन् वर्तमान व्यवहारिक चान्द्रमानेन स्वस्य श्री क्रोधिनाम संवत्सरे दक्षिणायने वर्ष ऋतु श्रावणमासे बहुलपक्षे गोत्रः नामधेयः देवता आलय प्रांगण सकल देवतानुग्रह प्रसाद वीक्षणा फल सिद्ध्यर्थे प्रातः काले श्रीमन्महागणोरुद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नः शान्तिः तत्र स्थितो ब्रह्म मध्ये मातृगुणास्पदा कुक्षुसागराः सर्वे सप्तद्वीपाः सुन्दरार्पेदो धैर्यवेदः सामवेदो अक्षरमणः योगश्यामः सत्यमावः सर्वा देवता आवो भूर्भुवस्वराप ओम गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु समर्पयामि श्रीमन्महागणाधिपतये नमः पादयोः बाह्यं समर्पयामि श्रीमन्महागणाधिपतये नमः हस्तयोः अर्घ्यं समर्पयामि श्रीमन्महागणाधिपतये नमः मुखे शुद्ध आचमनं समर्पयामि श्रीमन्महागणाधिपतये नमः स्नपयामि आपो इष्ठामयो मुन्दुनि आपो इष्ठामादरः तस्मा अरङ्गमामगो यस्य क्षया यजिन्मथा नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं हतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तातु अवपुरस्तातु अवोत्तरात्तातु अवदक्षिणात्तातु अवचोर्ध्वात्तातु अवाद्धरात्तातु सर्वतो मां पाहि पाहि समन्ताम् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः
त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यमस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सुवरों गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं कारेण रद्धम् एतत्तमनुस्वरूपं ककारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्च आन्त्यरूपं बिन्धुरुत्तररूपं स्नातकाय धीमहि तन्नो दन्तिः प्रचोदयात् लंबोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः। शांता साग्निना शांता सामे शांता शुकुं शमयतो अंतरिक्षकुं शांतं तद्वायुना शांतं तन्मे शांतकुं शुकुं शमयतो यौ शांता सादित्येन शांता सामे शांता शुकुं शमयतो पृथिवी शांतिरंतरिक्षकुं शांतिर्द्यौ शांतिर्दिशश्शान्तिरवान्तर दिशा शांतिरग्निश्शान्तिर्वायुश्शान्तिरादित्यश्शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापश्शान्तिर्वनस्पतयश्शान्तिर्गौः शान्तिरजा शान्तिरश्वशान्तिः पुरुषशान्तिर्ब्रह्म शान्तिः ब्राह्मणः शान्तिर्शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः नयाहं शान्त्या सर्वशान्त्या मह्यं विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः एह श्रेष्ठ ह्रेष्ठ धृतिष्ठ तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानिमोत्तिष्ठन्तमनोत्तिष्ठन्तु मामागुश्रेष्ठ श्रेष्ठ धृतिष्ठ तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाशिषुः भद्रं कर्णेभिः शृणुयाम देवा स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः सहना भवतु सहै ॐ शान्ति शान्ति शान्तिः श्री महागणाधिपतिदेवताभ्यो नमः अभिषेचनानन्तरं कर्पूरानन्दमङ्गलदिव्यनीराजनं सम्राजिञ्च विराजिञ्चाधिश्रीर्याचनो गृहे लक्ष्मीराष्ट्रस्यां खेतयामासकुं सृजामसि श्रीमन्महागणाधिपतिदेवताभ्यो नमः कर्पूरानन्दमङ्गलदिव्यनीराजनं दर्शयामि नीराजनान्ते शुद्ध आचमनं समर्पयामि नमस्करोमि गजानन भगवान की जय हर नमः पार्वतीपतये हर हर महादेव हर అయితే ఈ పూట ఉపవాసమేనా ఇక विश्वाभूतानि सदृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मनुषे अधो ये अस्य तत्त्वानोऽहं ते धर्मनो हेतिरस्मान्मृडक्तविश्वतः अधो ये क्षितिस्तवारे अस्मिन् देहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः
वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय विषीमते पथीनां पतये नमो नमो बब्लुषाय विद्याधिनेन्द्राणां पतये नमो नमो हरिकेशाय कीर्तिने पुष्टानां पतये नमो नमो भवस्य हेतीतिरतां पतये नमो नमो रुद्राय ददामिने क्षेत्राय ज्ञानां पतये नमो नमः सुगाविभ्यो दिघातुं सद्यो पुष्टदां पतये नमो नमो सुमभ्यो नक्तण्डाभ्यः कृष्णानां पतये नमो नमो उष्णीषिणे विष्टाय गुरुजानां पतये नमो वैषुमभ्यो दन्वादिभ्यश्च वो नमो नमः आनेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयुच्यभ्यो सुजभ्यश्च वो नमो नमोऽस्यभ्यो विद्युद्भ्यश्च वो नमो नमः आसीनेभ्यः श्रियानेभ्यश्च वो नमो नमः साधिनीकेभ्यो नित्यतेभ्यश्च वो नमो नमः आनेभ्यश्च वो नमो नमः वृक्षेभ्यो विरूपेभ्यो विष्णुतेभ्यश्च वो नमो नमो महाभ्यः क्षुषकेभ्यश्च वो नमो नमो अर्थिभ्यो रथेभ्यश्च वो नमो नमः पुण्यश्रेष्ठेभ्यो निषादेभ्यश्च वो नमो नमः शुक्रेभ्यो धर्मकृभ्यश्च वो नमो नमो मृगयोभ्यश्च अस्सलामुअलैकुम सद्दाम भाई। मैं आज तक शाम को 8 बजे होता भाई 8 8:30 कल वहाँ 3-4 बजे कल हो आता मैं 3-4 बजे कल हो गई तो मैं लम्बा शुरू खाने के मैं हैदराबाद सुकुंटा नमो क्षीरदेभ्यो नमो चिन्मद्देभ्यो नमः आनिरादेभ्यो नमः आमीकेभ्यः जामे हिरण्यवर्धनं भूवार्मणवर्धनाभ्यो श्रीयमामृताभ्यो प्रेमपकर्मिजामे हिरण्यवर्धनं भूवार्मणवर्धनाभ्यो श्रीयमामृताभ्यो योर्मत्याय हन्तवेतान्यज्ञस्यमाय यात्रानमयिदामहे मुक्तवे स्वाहा मुक्तवे स्वाहा प्राणायामोन्धिरस्वमाय शान्तकः तेनान्येन आप्याय स्वाहा नमो रुद्राय नमः प्रयोदृष्टमे पुत्रधर्मे सत्तरष्टमे नवदष्टमे एकविंशतिष्टमे प्रयोविंशतिष्टमे पद्माविंशतिष्टमे सप्तविंशतिष्टमे नवविंशतिष्टमे एकत्रिंशतिष्टमे त्रयस्त्रिंशतिष्टमे चतुष्षष्टमे अष्टविंशतिष्टमे एकादशमे षोडशमे विंशतिष्टमे चतुर्विंशतिष्टमे अष्टाविंशतिष्टमे नवविंशतिष्टमे षट्विंशतिष्टमे चत्वारिंशतिष्टमे चतुष्चत्वारिंशतिष्टमे येषां पुरुषाणां येषां पशूनां माधेर्मा रोमो येषां అనసూయకు దూర్వాసుడు జనించి శివ ఓం నమః శివాయ అతని కోపము జగతికి మేలట ఇది శంకరుని లీల హర ఓం నమః శివాయ శబ్దం నమః శివాయ हर हर महादेव हर ओके नमः शिवाय ओम नमः शिवाय नमः शिवाय ओम नमः शिवाय నర్మద తటమున ప్రణవ రూపముతో వెలసెను ఓంకారలింగం శివ ఓం నమః శివాయ కేదారగిరిపై వెలసిన లింగం కేదారేశ్వరలింగం హర ఓం నమః శివాయ వేదం నమః శివాయ పఠనం నమః శివాయ యోగం నమః శివాయ భావం నమః శివాయ సౌరాష్ట్రములో శుభములు కూర్చగ సోమనాథుడై వెలసి శివ ఓం నమః శివాయ ఆంధ్రదేశమున శ్రీ గిరి నందిని నందిత మేధిని విశ్వ వినోదిని నందనుతే గిరివర వింధ్య శిరోధిని వాసిని విష్ణు
ये रोचने सूर्यस्याभिसर्गाः ये दिवं देवीमनुसञ्चरन्ते मेषाः श्रेषानुयन्ति कामम् एभ्यः सर्पेभ्यो मधुमद्युहोमि नमो अस्तु सर्पेभ्यो एके च पृथिवीमनु ये अन्तरिक्षे ये दिविदेभ्यः सर्पेभ्यो नमः ये दोरोचने दिवो ये वा सूर्यस्य रश्मिषु येषामप्सु सदः कृतन्तेभ्याय नमः ॐ गुहाय नमः ॐ शमुखाय नमः ॐ कालनेत्रसाय नमः ॐ पितावाद्य नमः ॐ शिवस्वामिने नमः ॐ स्वामिने नमः ॐ एकवर्णाय नमः त्रिवर्णाय नमः त्रिवर्णाय नमः समनोहराय नमः चतुर्वर्णाय नमः चतुर्वर्णाय नमः शक्तिहस्तं विरूपाक्षं शिखिवाहनचरणं दारुणं विपुरोदग्धं भावये कोटध्वं हरे देवसेना समेत सुब्रह्मण्येश्वर स्वामिने नमः అది కూడా పెట్టొచ్చా బోర్డు పెట్టి ఆగిద్దా బోర్డు అది ఆగిద్దా అది కూడా పెట్టు राघवेंद्र स्वामी देवता मध्याराधन वर्ते नैथाशक्ति अन्योन्य ब्राह्मणकेन यजमान सहायेन यथाशक्तिः राघवेंद्र स्वामी नाम सहकाराजानां अयिलांजनेय स्वामी देवताये नमो नमः पंचामृत अभिषेक सहित अलंकार सहित पादपूज्य कनकाभिषेक यथाशक्ति अष्टोत्तर पारायण सहित गंध पुष्प धूप दीप नैवेद्य अलंकारार्थे अलंकार भ्रांत सेवा ध्रुव आदित्वान् रवे वैष्णवे देवरेन्द्रवे श्री राघवेन्द्र गुरवे नमः चन्द्रयालवे
టైగర్ కొంచెం కొద్దిగా పక్క జరగ టైగర్ आचमनं समर्पयामि नमस्करोमि ईश्वर भगवान की जय भगवान की जय आंजनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् कामेश्वरो शरणो ददातु प्रेराय वैश्रवः ओम तदात्मा ओम तत्सत्यम ओम तत्सर्वं सरस्वती गुहायां विश्वमूर्ति स्वमये समर्पयामि प्रदक्षिणे नमस्कारामि यानिकानि बाबानि धर्माणि राजमान कृपया रक्षा रक्षापीश्वर पूर्वक नमस्कारान् समर्पयामि सकल दुष्टारिष्टशामि